श्री परमात्मने नमः। अथ पंचदशोऽध्याय। श्री भगवानुवाच ऊर्ध्वमूलमदशाखमश्वत्थं प्राहुरव्ययं छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवेत्। अधश्च श्रवणं प्रसृताः सशेषाः गुणप्रवर्धा विषयः प्रमादा। अधश्च मूलान्यनुसन्ततानि कर्मानुबन्धनी मनुष्यलोके। न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलमसङ्गशस्त्रेण दृढेन चित्वा ततः परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः। त्वमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी। निर्माणमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामा। द्वन्द्वे विमुक्ता सुखदुःखसङ्गे गच्छन्त्यमूढा पदमव्ययं तत्। न तद्भासते सूर्यो न शशाङ्को न पावक यद्गत्वा न निवर्तन्ते तदाहं परमं मम। ममेवांशो जीवलोके जीवभूतसनातन। मनसस्तानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यवाप्नोति यच्चाप्युत्क्रान्तीश्वरः। गृहीत्वेतानि संयाति वायुर्गन्धानि वास्यात्। श्रोत्रं चक्षुस्पर्शनं च रसनं घ्राणमेव च। अधिष्ठाय मनश्चाय विषयानुपसेवते। उत्क्रान्तं सतं वापि भुञ्जानं वा गुणान्वितं। विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं। यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः। यदादित्यगतं तेजो जगद्भासते अखिलं। यश्चन्द्रमसि यच्चाग्नो ततेजो विधिमामकम्। गामावेश्य च भूतानि धारयाम्यहमोजसा। पुष्णामि चोष्मि सर्वा सोमो भूत्वा रसात्मकः। अहं वैश्वानरो भूत्वा प्राणिनामाश्रितः। प्राणापानसमायुक्तः पञ्चाननं चतुर्विधं। सर्वस्य चाहं हरिर्नवेष्टो मतः स्मृतिर्ज्ञानमपोहनं च। वेदेश सर्वैरहमेव वेद्यो वेदान्तवेदविदेव चाहं। द्वाविमो पुरुषो लोके सरसाक्षर एव च। सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहरत्। यो लोकत्रयमाविश्य बिभर्त्वय ईश्वरः। यस्मात् सर्वमतीतो अहम् अक्षरादपि चोत्तमः। अतो अस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। यो मामेव सम्मूढो जानाति पुरुषोत्तमः स सर्वविद् भजन्ति मां सर्वभावेन भारत। इति गुह्यतं शास्त्रमिदमुक्तं मया नघ। एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृतश्च भारत। इति गुह्यतं शास्त्रमिदमुक्तं मया नघ। एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृतश्च भारत। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्ण अर्जुन संवादे पुरुषोत्तम योगो नाम पंचदशोऽध्याय। श्रीकृष्णार्पणमस्तु।